श्रीमद्वाल्मीकि रामायणं सुन्दरकाण्डम् 51 सर्गः। तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यम् अर्थवत् अव्यग्रह तम् उवाच दशाननम् अहं सुग्रीवसन्देशात् इह प्राप्तः तव अन्तिके राक्षसेश हरीशः त्वां भ्राता कुशलमब्रवीत्। भ्रातुः शृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थसहितं वाक्यम् इह च अमुत्र च क्षमं। राजा दर्शतो नाम वाजिमान् पितेव बन्धुः लोकस्य सुरेश्वर समद्युतिः ज्येष्ठः तस्य महाबाहुः पुत्रः प्रियतरः प्रभुः। पितुर्निदेशात् निष्क्रान्तः प्रविष्टः दण्डकावनं लक्ष्मणेन सह भ्राता सीतया सह भार्यया। रामो नाम महातेजा धर्म्यं पन्थानम् आश्रितः तस्य भार्या जनस्थाने भ्रष्टा सीता इति विश्रुता। वैदेहस्य सुता राज्ञः जनकस्य महात्मनः मार्गमाणस्तु तां देवीं राजपुत्रः सह अनुजः ऋष्यमोकम् अनुप्राप्तः सुग्रीवेण च सङ्गतः तस्य तेन प्रतिज्ञातं सीतायाः परिमार्गणं सुग्रीवस्य अपि रामेण हरिराज्यं निवेदितुं ततस्तेन मृदे हत्वा राजपुत्रेण वालिनं सुग्रीवः स्थापितः राज्ये हरिरुक्षाणां गणेश्वरः त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः स तेन निगतः सङ्ख्ये शरेण एकेन वानरः स सीता मार्गणे व्यग्रः सुग्रीवः सत्यसङ्गरः हरिन् सम्प्रेषयामास दिशः सर्वाः हरीश्वरः तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते हि अधश्च उपरि च अम्बरे वैनतेयसमाः केचित् तत्र अनिलोपमाः असङ्गतयः शीघ्राः हरिवीराः महाबलाः। अहं तु हनुमान् नाम मारुतस्य औरसस्सुतः सीतायास्तु कृते तूर्णं शतयोजनमायतं समुद्रं लङ्घयित्वा एव त्वां दिदृक्षुः इह आगतः भ्रमता च मया दृष्टा गृहे ते जनकात्मजा तद्भवान् दृष्टधर्मार्थः तपकृतपरिग्रहः परदारान् महाप्राज्ञ न उपरोधुं त्वम् अर्हसि न हि धर्मविरुद्धेषु बहु उपायेषु कर्मसु मूलगादिषु सज्जन्ते बुद्धिमन्तः भवद्विदाः कश्च लक्ष्मणमुक्तानां रामकोप अनुवर्तिनां शराणाम् अग्रतः स्थातुं शक्तः देव असुरेषु अपि न चापि त्रिषु लोकेषु राजन् विद्येत कश्चन राघवस्य वलीकं यः कृत्वा सुखम् अवाप्नुयात् त्रिकालहितं वाक्यं धर्म्यम् अर्थ अनुयायी च मन्यस्व नरदेवाय जानकी प्रदीयतां दृष्टा हि इयं मया देवी लब्धं यदिह दुर्लभम् उत्तरं कर्म यत् शेषं निमित्तं तत्र राघवः लक्षिता इयं मया सीता तथा शोकपरायणा गृहे यां न अभिजानासि पञ्चास्याम् इव पन्नगी न इयं जरयितुं शक्या स असुरैः अमरैरपि विषसंस्पृष्टम् अत्यर्थं भुक्तम् अन्नमिव ओजसा तपस्सन्तापलब्धः ते सो अयं धर्मपरिग्रहः न स नाशयितुं न्यायः आत्मप्राणपरिग्रहः अवद्यतां तपोभिः यां भवान् सम् अनुपश्यति आत्मनः स असुरैः देवैः हेतुः तत्रापि अयं महान् सुग्रीवः न च देवो अयं न यक्षः न च राक्षसः मानुषः राघवः राजन् सुग्रीवश्च हरीश्वरः तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि न तु धर्म उपसंहारम् अधर्मफलसंहितं तदेव फलम् अन्वेति धर्मश्च अधर्मनाशनः प्राप्तं धर्मफलं तावत् भवता न अत्र संशयः फलम् अस्य अपि अधर्मस्य क्षिप्रमेव प्रपश्यसे जनस्थानवदं बुद्ध्वा वालिनश्च वदं तथा रामसुग्रीवसख्यं च बुद्ध्यस्व हितम् आत्मनः कामं खलु अहमपि एकः स वाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तः तस्य एष तु न निश्चयः रामेण हि प्रतिज्ञातं हर्यरुक्षगणसन्निधौ उत्सादनम् अमित्राणां सीता यैः तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयात् अन्यः किं पुनः त्वद्विदो जनः यां सीता इति अभिजानासि या इयं तिष्ठति ते गृहे कालरात्रीति तां विद्धि सर्वलङ्काविनाशिनीं तद् अलङ्कारपाशेन सीता विग्रहरूपिणा स्वयं स्कन्दावसक्तेन क्षेमम् आत्मनि चिन्त्यताम्।
सीतायाः तेजसा दग्धां रामकोपप्रदीपितां दह्यमानाम् इमां पश्य पुरीं साट्टप्रतोलिकां स्वानि मित्राणि मन्त्रींश्च ज्ञातीन् भ्रातुं सुतान् हितान् भोगान् दारांश्च लङ्कां च मा विनाशम् उपानय सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य स भूतान् स चराचरान् पुनरेव तथा स्रष्टुं शक्तः रामः महायशाः देवासुरनरेन्द्रेषु यक्षरक्ष उरगेषु च विद्याधरेषु नागेषु गन्धर्वेषु मृगेषु च सिद्धेषु किन्नरेन्द्रेषु पतत्रिषु च सर्वत्र सर्वभूतेषु सर्वकालेषु नास्ति सः यो रामं प्रति युध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्य इह कृत्वा विप्रियम् ईदृशं रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवाश्च दैत्याश्च निशाचरेन्द्र गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ताः समरेषु सर्वे ब्रह्मा स्वयंभूश्चतुराननो वा रुद्रस्त्रिनेत्र त्रिपुरान्तको वा इन्द्रो महेन्द्रः सुरनायको वा स्थातुं न शक्ता युधि राघवस्य स सौष्ठव उपेतम् अधीनवादिनः कपेः निशम्य अप्रतिमः अप्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशत् तस्य वदं महाकपेः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 51 सर्गः। सीतारामाभ्यां नमः। 52 सर्गः। स तस्य वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयत् वदं तस्य रावणः क्रोधमूर्छितः वदे तस्य समाज्ञप्ते स रावणेन दुरात्मना निवेदितवतः दौत्यं न अनुमेने विभीषणः तं रक्षोधिपतिं क्रुद्धं तच्च कार्यम् उपस्थितं विदित्वा चिन्तयामास कार्यं कार्यविधौ स्थितः निश्चितार्थः ततः साम्ना पूज्यं शत्रुजित् अग्रजम् उवाच हितम् अत्यर्थं वाक्यं वाक्यविशारदः क्षमस्वरोषं त्यजराक्षसेन्द्र प्रसीद मे वाक्यम् इदं शृणुष्व वदं न कुर्वन्ति परावरज्ञा दूतस्य सन्तः वसुधाधिपेन्द्राः राजन् धर्मविरुद्धं च लोकवृत्तेश्च गर्हितं तव च असदृशं वीर कपेः अस्य प्रमापणं धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः परावरज्ञः भूतानां त्वमेव परम अर्थवित् गृह्यन्ते यदि रोषेण त्वादृशौ अपि विचक्षणाः ततः शास्त्रविपश्चित्वं श्रम एव हि केवलं तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्र दुरासद युक्तायुक्तं विनिश्चित्य दूतदण्डो विधीयताम्। विभीषणवचः श्रुत्वा रावणो राक्षसेश्वरः कोपेन महता आविष्टः वाक्यमुत्तरमब्रवीत् न पापानां वदे पापं विद्यते शत्रुसूदन तस्मात् इमं वदिष्यामि वानरं पापकारिणम् अधर्ममूलं बहुदोषयुक्तम् अनार्यजुष्टं वचनं निशम्य उवाच वाक्यं परमार्थतत्त्वं विभीषणः बुद्धिमतां वरिष्ठः प्रसीद लङ्केश राक्षसेन्द्र धर्मार्थतत्त्वं वचनं शृणुष्व दूतानवद्याः समयेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः असंशयं शत्रुः अयं प्रवृद्धः कृतं हि अनेन अप्रियम् अप्रमेयं न दूतवद्यां प्रवदन्ति सन्तः दूतस्य दृष्टः बहवो हि दण्डाः वैरोप्यमङ्गेषु कषाभिघातः मौढ्यं तदा लक्षणसन्निपातः एतान् हि दूते प्रवदन्ति दण्डान् वदस्तु दूतस्य नः श्रुतोऽस्ति कथं च धर्मार्थविनीतबुद्धिः परावरप्रत्ययनिश्चितार्थः भवद्विधः कोपवशे हि तिष्ठेत् कोपं न गच्छन्ति हि सत्त्ववन्तः न धर्मवादे न च लोकवृत्ते न शास्त्रबुद्धिग्रहणेषु वापि विद्येत कश्चित् तव वीरतुल्यः त्वं हि उत्तमः सर्वसुरासुराणां पराक्रम उत्साहं मनस्विनां च सुरासुराणाम् अपि दुर्जयेन त्वया अप्रमेयेण सुरेन्द्रसङ्गाः जिताश्च युद्धेषु असकृत् नरेन्द्राः इत्थं विदस्यामर दैत्यशत्रोः शूरस्य वीरस्य तव अजितस्य कुर्वन्ति वीराः मनसा अपि अलीकं प्राणैर्विमुक्ता न तु भोः पुरा ते
न चापि अस्य कपेः गाते कञ्चित् पश्यामि अहं गुणं तेषु अयं पात्यतां दण्डः यैः अयं प्रेषितः कपिः साधुर्वा यदि वा असाधुको परैः एष समर्पितः ब्रुवन् परार्थं परवान् न दूतः वदमर्हति अपि च अस्मिन् हते न अन्यं राजन् पश्यामि केचरम् इह यः पुनरागच्छेत् परं पारं महोदधेः तस्मात् न अस्य वधे यत्नः कार्यः परपुरञ्जय भवान् स इन्द्रेषु देवेषु यत्नमास्तातुमर्हति अस्मिन् विनश्चेन हि भूतमन्यं पश्यामि यः तौ नरराजपुत्रौ युद्धाय युद्धप्रिय दुर्विनीतौ उद्योजयेत् वै भवता निरुद्धौ पराक्रम उत्साहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दननैरृतानां युद्धाय निर्नाशयितुं न युक्तं हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विनः शस्त्रभृतां वरिष्ठाः कोपप्रशस्ताः सुभृताश्च योधाः तदा एकदेशेन बलस्य तावत् केचित् तव आदेशकृतो अद्य यान्तु तौ राजपुत्र उपगुह्य मूढौ परेषु ते भावयितुं प्रभावं निशाचराणामधिपो अनुजस्य विभीषणस्य उत्तमवाक्यमिष्टं जग्राहबुद्ध्या सुरलोकशत्रुः महाबलः राक्षसराज्यमुख्यः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 53 सर्गः। सीतारामाभ्यां नमः। 53 सर्गः। तस्य तद्वचनं श्रुत्वा दशग्रीवः महात्मनः देशकालहितं वाक्यं भ्रातुः उत्तरमब्रवीत् सम्यक् उक्तं हि भवता दूतवद्या विगर्हिता अवश्यं तु वदाय अन्यः क्रियतामस्य निग्रहः कपीनां किल लाङ्गूलम् इष्टं भवति भूषणं तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु ततः पश्यन्तु अमुं दीनम् अङ्गवैरूप्यकर्षितं सुमित्रज्ञातयः सर्वे बान्धवाः सुहृज्जनाः आज्ञापयत् राक्षसेन्द्रः पुरं सर्वं स चत्वरं लाङ्गूलेन प्रदीप्तेन रक्षोभिः प्रणीयतां तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्कशाः वेष्टन्ते तस्य लाङ्गूलं जीर्णैः कार्पासिकैः पटैः संवेश्यमाने लाङ्गूले व्यवर्धतमहाकपिः शुष्कम् इन्धनमासाद्य वनेषु इव हुताशनं तैलेन परिशिच्य अथ ते अग्निं तत्र उपपादयन् लाङ्गूलेन प्रदीप्तेन राक्षसान् तान् अताडयत् रोष अमर्ष परितात्मा बालसूर्यसम आननः स भूयः सङ्गतैः क्रूरैः राक्षसैः हरिपुङ्गवः सहस्त्रीबालवृद्धाश्च जग्मुः प्रीतिं निशाचराः निबद्धः कृतवान् वीरः तत्कालसदृशीं मतिं कामं करुणे मे शक्ता निबद्धस्य अपि राक्षसाः चित्वा पाशान् समुत्पत्य हन्याम् अहम् इमान् पुनः यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात् निबन्धनन्ते दुरात्मानः न तु मे निष्कृतिः कृता सर्वेषामेव पर्याप्तः राक्षसानाम् अहं यदि किं तु रामस्य प्रीत्यर्थं विषहिष्ये अहम् ईदृशं लङ्का चारयित्वयितव्या मे पुनरेव भवेत् इति रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानतः अवश्यमेव द्रष्टव्या मया लङ्कानिशाक्षये कामं बध्नन्तु मे भूयः पुच्छस्य उद्दीपनेन च पीडां कुर्वन्ति रक्षांसि न मे अस्ति मनसः श्रमः ततस्ते संवृत आकारं सत्त्ववन्तं महाकपिं परिगृह्य ये हृष्टाः राक्षसाः कपिकुञ्जरं शङ्खभेरीनिनादैश्च घोषयन्तः स्वकर्मभिः राक्षसाः कर्माणः चारयन्ति स्म ताम्पुरी अन्वीयमानः रक्षोभिः ययौ सुखम् अरिन्दमः हनुमान् चारयामास राक्षसानां महापुरी अथ अपश्यद्विनविमानानि विचित्राणि महाकपिः संवृतान् भूमिभागांश सुविभक्तांश चत्वरान् रत्याश्च गृहसंवादाः कपिः शृङ्गाटकानि च तथा रत्या उपरथ्याश्च तथैव च गृहान्तरान् चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चार इत्येव स राक्षसाः स्त्रीबालवृद्धाः निर्जग्मुः तत्र कुतूहलात् तं प्रदीप्तलाङ्गूलं हनुमन्तं दिदृक्षवः दीप्यमाने ततस्तस्य लाङ्गूल अग्रे हनुमतः राक्षसः ताः विरूपाच्यः शंसुः
देव्याः तद् अप्रियं यः त्वया कृतसंवादः सीते ताम्रमुखः कपिः लाङ्गूलेन प्रदीप्तेन स एष परिणीयते। श्रुत्वा तद्वचनं क्रूरम् आत्म अपहरणोपमं वैदेही शोकसन्तप्ता हुताशनमुपागमत् मंगल अभिमुखी तस्य सा तदा आसीत् महाकपेः उपतस्थे विशालाक्षी प्रयता हव्यवाहनं यदि अस्ति पतिशुश्रूषा यदि अस्ति चरितं तपः यदि वा तु एकपत्नीत्वं शीतो भव हनूमतः यदि किञ्चित् अनुक्रोशः तस्य मयि अस्ति धीमतः यदि वा भाग्यशेषो मे शीतो भव हनूमतः यदि मामृतसम्पन्नां तत्समागमलालसां स विजानाति धर्मात्मा शीतो भव हनूमतः यदि मां तारयेत् आर्यः सुग्रीवः सत्यसङ्ग्रहः अस्मात् दुःख अम्बु सम्प्रोदात् शीतो भव हनूमतः। ततः तीक्ष्ण अर्चिः अव्यग्रः प्रदक्षिण शिखो अनलः जज्ज्वाल मृगशाभाक्ष्याः संशन् इव शुभं कपेः हनुमज्जनकश्चैव पुच्छ अनलयुतो अनिलः ववो स्वास्थ्यकरः देव्याः प्राळेय अनिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामासवानरः प्रदीप्तो अग्निः अयं कस्मात् न मां दहति सर्वतः दृश्यते च महाज्वालः करोति च न मे रुजं शिशिरस्य इव सम्पातः लाङ्गूलाग्रे प्रतिष्ठितः अथवा तद् इदं व्यक्तं यद्दृष्टं प्लवतां मया रामप्रभावात् आश्चर्यं पर्वतः सरितां पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्थं सम्भ्रमः तादृक् किम् अग्निः न करिष्यति सीतायाश्च आनृशंसेन तेजसा राघवस्य च पितुश्च मम सख्येन न मां दहति पावकः भूयः चिन्तयामास मुहूर्तं कपिकुञ्जरः कथम् अस्मद् विदस्ये इह बन्धनं राक्षस अधमैः कथम् अस्मद्विदस्य इह बन्धनं राक्षस अधमैः प्रतिक्रिया अस्य युक्ता स्यात् सती मह्यं पराक्रमे ततः छित्त्वा स तान् पाशान् वेगवान् वै महाकपिः उत्पपात अथ वेगेन ननाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गम् इव उन्नतं विभक्तरक्षसंवादम् आससाद अनिलात्मजः स भूत्वा शैलसङ्काशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तः बन्धनानि शातयत् विमुक्तश्च अभवत् श्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददृशे परिगं तोरणमाश्रितं स तं गृह्य महाबाहुः कालाय स परिष्कृतं रक्षिणः तान् पुनः सर्वान् सूदयामास मारुतिः सतान् निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृत अर्चिमाली प्रकाशित आदित्य इव अर्चिमाली इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 53 सर्गः सीतारामाभ्यां नमः। 54 सर्गः वीक्षमाणस्ततो लङ्कां कपिः कृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयत् किं नो खलु अवशिष्टं मे कर्तव्यम् इह साम्प्रतं यदि येषां रक्षसां भूयः सन्तापजननं भवेत् वनं तावत् प्रमथितं प्रकृष्टा राक्षसा हताः बल एकदेशः चपितः शेषं दुर्गविनाशनं दुर्गे विनाशिते कर्म भवेत् सुख परिश्रमम् अल्पयत्ने कार्यम् अस्मिन् मम स्यात् सफलश्रमः यो हि अयं मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्यायं कर्तुं येभिः गृहोत्तमैः ततः प्रदीप्तलाङ्गूलः स विद्युत् इव तोयदः भवन अग्रेषु लङ्कायाः विचचार महाकपिः गृहात् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमाणः हि असन्त्रस्तः प्रासादांशचचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निं तत्र विनिक्षिप्य श्वसन् समोबली ततो अन्यत् पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमान् अग्निं काल अनल शिकोपमं वज्रदंशस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः तथा च इन्द्रजितः वेश्म तदा ददाह हरियूतपः जम्बुमालेः सुमालेश्च ददाह भवनं ततः रश्मिकेतोश्च भवनं सूर्यशत्रोश्च तथैव च ह्रस्वकर्णस्य दंशस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च करालस्य विशालस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः यज्ञशत्रोश्च
भवनं ब्रह्मशत्रोस्तथैव च वर्जयित्वा महातेजा विभीषण गृहं प्रति क्रममाणः क्रमेण एव ददाह हरिपुङ्गवः तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेषु रुद्धिमतां रुद्धिं ददाह कपिकुञ्जरः सर्वेषां सम् अतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससाद लक्ष्मीवान् रावणस्य निवेशनं ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्काशे नानामङ्गलशोभिते प्रदीप्त अग्निम् उत्सृज्य लाङ्गूल अग्रे प्रतिष्ठितं ननाद हनुमान् वीरः युगान्तजलदो यथा श्वसनेन च संयोगात् अतिवेगः महाबलः कालाग्निरिव जज्ज्वाल प्रावर्धत हुताशनः प्रदीप्तमग्निं पवनः तेषु स्वेष्मेषु चारयन् तानि काञ्चन जालानि मुक्तामणिमयानि च भवनानि वैशीर्यन्त रत्नवन्ती महान्ति च तानि भग्नविमानानि निपेतुः वसुधातले भवनानि इव सिद्धानाम् अम्बरात् पुण्यसंचये संज्ञे तुमुलः शब्दः राक्षसानां प्रदावतां स्वे स्वे गृहपरित्राणे भग्न उत्साह उज्जितश्रियां नूनम् एषः अग्निः आयातः कपिरूपेण हा इति क्रन्दन्त्यः सहसा पेतुः स्तनन्दयधराः स्त्रियः काश्चिद् अग्निपरीताङ्ग्यः कर्मेभ्यः मुक्तमूर्धजाः पतन्त्यः रेजिरे अभ्रेभ्यः सौदामन्य इव अम्बरात् वज्रविद्रुमवैडूर्य मुक्ता रजत संहतान् विचित्रान् भवनात् धातून् स्यन्दमानान् ददर्शसः न अग्निः तृप्यति काष्ठानां तृणानां च यथा तथा हनुमान् राक्षसेन्द्रेणां वदे किञ्चित् न तृप्यति न हनुमत् विशस्तानां राक्षसानां वसुन्धरा हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद् रुद्रेण त्रिपुरं यथा ततः लङ्कापुरपर्वताग्रे समुत्थितः भीमपराक्रमः अग्निः प्रसार्य चूडावलयं प्रदीप्तः हनुमता वेगवता उपसृष्टः युगान्तकालानलतुल्यरूपः स मारुतः अग्निः बभ्रदे दिवस्पृक् विधूमरश्मिः भवनेषु सक्तः रक्षशरीर आज्य समर्पित अर्चिः आदित्यकोटिसदृशः सुतेजः लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैः अनेकैः अशनिप्ररूढैः बिन्दन्निव अण्डं बभौ महा अग्निः तत्र अम्बरात् अग्निः अतिप्रवृद्धः रुक्षप्रभः किंशुक पुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाः प्रचकाशिरे अभ्राः वज्री महेन्द्र त्रिदशेश्वरो वा साक्षात् यमो वा वर्णो अनिलो वा रुद्र अग्निः अर्कः धनदश्च सोमः न वानरो अयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य लोकस्य धातुश्चतुराननस्य इह आगतः वानरूपधारी रक्ष उपसंहारकरः प्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशाय परं सुतेजः अचिन्त्यमव्यक्तमन अनन्तमेकं स्वमायया साम्प्रतम् आगतं वा इत्येवमुचुः बहवो विशिष्टाः रक्षो गणाः तत्र समेत्य सर्वे प्राणिसङ्गां सगृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसाः स अश्वरथा स नागाः स पक्षिसङ्गाः स मृगा सवृक्षाः रुरोदधीना तुमुलं सशब्दं हा तातः पुत्रककान्तमित्र हा जीवित आशा अङ्गहतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दः कृतः घोरतरः सुभीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनुमतः क्रोधबलाभिभूता बभूव शाप उपहता इव लङ्का स सम्भ्रमं त्रस्तविषण्णरक्षसां समुज्ज्वलत् उज्ज्वलत् ज्वालहुत हुताशन अंकितां ददर्श लङ्कां हनुमान् महामनाः स्वयंभुः एषः उपहताम् इव अवनिम्
स सम्भ्रमं त्रस्तविषण्णराक्षसां समुज्ज्वलज्वालहुताशन अङ्कितां ददर्श लङ्कां हनुमान् महामनाः स्वयंभुरोष उपहिताम् इव अवनिं भुङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं तां ग्रहरत्नमालिनीं तस्थौ हनुमान् पवनात्मजः कपिः स राक्षसान् तान् सुबहुंश्च हत्वा वनं च भङ्क्त्वा बहुपादपं तत् विसृज्य रक्षो भवनेषु च अग्निं जगाम रामं मनसा महात्मा ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुभुः देवगणाश्च सर्वे देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरपन्नगाश्च भूतानि सर्वाणि महान्ति तत्र जग्मुः परां प्रीतिम् अतुल्यरूपां भुङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं भीमां रराज स महाकपिः ग्रह अग्रय शृङ्गाग्रतले विचित्रे प्रतिष्ठितः वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजत आदित्य इव अर्चिमाली लङ्कां समस्तां सम्पीड्य लाङ्गूल अग्निं महाकपिः निर्वापयामास तदा समुद्रे हरिपुङ्गवः ततो देवाः गन्धर्वाः सिद्धाश्च परमऋषयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमं गताः तां दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिं कालाग्निरिति संचिन्त्य सर्वभूतानि तत्र सुः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 54 सर्गः सीतारामाभ्यां नमः। 55 सर्गः सन्दीप्यमानां वित्रस्तां त्रस्तरक्षोगणां पुरीम् अवेच्य हनुमान् लङ्कां चिन्तयामास वानरः तस्य अभूत्सु महान् त्रासः कुत्सा च आत्मनि अजायत लङ्कां प्रदहता कर्म किं स्वित् कृतमिदं मया धन्याः खलु महात्मानः ये बुद्ध्या कोपम् उत्थितं निरुन्दन्ति महात्मानः दीप्तम् अग्निमिव अम्बसा क्रुद्धः पापं न कुर्यात् कः क्रुद्धः हन्यात् गुरूनपि क्रुद्धः पर्षया वाचा नरः साधून् अधिक्षिपेत् वाच्य अवाच्यं प्रकुपितः न विजानाति कर्हिचित् न अकार्यमस्ति क्रुद्धस्य न अवाच्यं विद्यते क्वचित् यः समुत्पतितं क्रोधं क्षमया एव निरस्यति यथा उरगः त्वचं जीर्णं स वै पुरुष उच्यते दिगस्तु मां सुदुर्बुद्धिं निर्लज्जं पापकृत्तमम् अचिन्तयित्वा तां सीताम् अग्निदं स्वामिघातकं यदि दग्धातु इयं सर्वा नूनम् आर्या अपि जानकी दग्धा तेन मया भर्तुः हतं कार्यम् अजानता यदर्थम् अयम् आरम्भः तत्कार्यम् अवसादितं मया हि दगता लङ्कां न सीता परिरक्षिता ईषत् कार्यम् इदं कार्यं कृतम् आसीत् न संशयः तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः विनष्टा जानकी व्यक्तं न हि अदग्धः प्रदृश्यते लङ्कायाः कश्चित् उद्देशः सर्वा भस्मीकृता पुरी यदि तद्विहितं कार्यं मया प्रज्ञाविपर्ययात् इह एव प्राणान् संन्यासः ममापि हि अद्य रोचते किम् अग्नौ निपतामि अद्य अहोस्वित् वडवामुखे शरीरम् इह सत्त्वानां दद्मि सागरवासिनां कथं तु नु जीवता शक्यः मया द्रष्टुं हरीश्वरः तौ वा पुरुषशार्दूलौ कार्य सर्वस्वघातिना मया खलु तदा एव इदं रोषदोषात् प्रदर्शितं पतितं त्रिषु लोकेषु कपित्वम् अनवस्थितं दिगस्तु राजसंभावम् अनीशम् अनवस्थितम् ईश्वरेणापि यद् रागात् मया सीता न रक्षिता विनष्टायां तु सीतायां तौ उभौ विनशिष्यतः तयोः विनाशे सुग्रीवः स बन्धुर्विनशिष्यति एतदेव वच श्रुत्वा भरतः भ्रातृवत्सलः धर्मात्मा सह शत्रुघ्नः कथं शक्ष्यति जीवितुम् इक्ष्वाकुवंशे धर्मिष्ठे गते नाशम् असंशयं भविष्यन्ति प्रजाः सर्वाः शोकसन्तापपीडिताः तदहं भाग्यरहितः लुप्तधर्मार्थसङ्ग्रहः रोषदोषपरीतात्मा व्यक्तं लोकविनाशनः इति चिन्तयतः तस्य निमित्तानि उपपेदिरे पूर्वमपि उपलब्धानि साक्षात् पुनरचिन्तयत् अथ वाचारु सर्वांगी रक्षिता स्वेन तेजसा न नशिष्यति कल्याणी न अग्निः अग्नौ प्रवर्तते न हि धर्मात्मनः तस्य भार्याम् अमिततेजसः स्वचरित्र अभिगुप्तां तां
प्रष्टुम् अर्हति पावकः नूनं रामप्रभावेण वैदेह्याः सुकृतेन च यन्मां दहनकर्मा अयं न अदहत् हव्यवाहनः त्रयाणां भरतादीनां भ्रातॄणां देवता च या रामस्य च मनःकान्ता सा कथं विनशिष्यति यद्वा दहनकर्मा अयं सर्वत्र प्रभुः अव्ययः न मे दहति लाङ्गूलं कथम् आर्यां प्रदच्छति पुनश्च अचिन्तयत् तत्र हनुमान् विस्मितः तदा हिरण्यनाभस्य गिरेः जलमध्ये प्रदर्शनं तपसा सत्यवाक्येन अनन्यत्वाच्च भर्तरि असौ विनिर्दहेत् अग्निं न ताम् अग्निः प्रदक्ष्यति स तथा चिन्तयन् तत्र देव्या धर्मपरिग्रहं शुश्राव हनुमान् तत्र चारणानां महात्मनाम् अहो खलु कृतं कर्म दुर्विगाह्यं हनुमता अग्निं विसृजता तीक्ष्णं भीमं राक्षससद्मनि रक्षः स्त्रीबालवृद्धसमाकुलाः जनकोलाहल आत्माता क्रन्दन्तीव अद्रिकन्दरैः दग्धा इयं नगरी लङ्का साट्टप्राकारतोरणा जानकी न च दग्धा इति विस्मयो अद्भुत एव नः इति शुश्राव हनुमान् वाचं ताम् अमृतोपमां बुभुव च अस्य मनसः हर्षः तत्कालसम्भवः सनिमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमान् अभवत् प्रीतमानसः ततः कपिप्राप्तमनोरथार्थः ताम् अक्षतां राजसुतां विदित्वा प्रत्यक्षतस्थां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिं चकारे इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 55 सर्गः सीतारामाभ्यां नमः 56 सर्गः ततस्तु शिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्य अब्रवीत् दिष्ट्या पश्यामि त्वाम् इह अक्षतां ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तुः स्नेह अन्विता वाक्यं हनुमन्तम् अभाषत यदि त्वं मन्यसे तात वस एक अहम् इह अनग क्वचित् सुसंवृते देशे विश्रान्तः श्वः गमिष्यसि मम चैव अल्पभाग्यायाः सान्निध्यात् तव वानर शोकस्य अस्य अप्रमेयस्य मुहूर्तं स्यादभिक्षयः गते हि हरिशार्दूलः पुनः सम्प्राप्तये त्वयि प्राणेषु अपि न विश्वासः मम वानरपुङ्गव अदर्शनं च ते वीर भूयो मां धारयिष्यति दुःखतरं प्राप्तां दुर्मन शोककर्षिताम् अयं च वीरसन्देहः तिष्ठतीव मम अग्रतः सुमहत्सु सहायेषु हरिरुक्षेषु महाबलः कथं नो खलु दुष्पारं सन्तरिष्यति सागरं तानि हर्यरुक्षसैन्यानि तव्वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्यापि लङ्घने शक्तिः स्याद्वैनतेयस्य तव वा मारुतस्य वा तद् अत्र कार्यनिर्बन्धे समुत्पन्ने दुरासदे किं पश्यसि समाधानं त्वं हि कार्यविशारदः काममस्य त्वम् एव एकः कार्यस्य परिसाधने पर्याप्तः परवीरज्ञ यशस्यस्ते फलोदयः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबल अर्दनः मां नयेति काकुत्स्थः तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवति आहवशूरस्य तथा त्वम् उपपादय तद् अर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्य हनुमान् वीरः वाक्यमुत्तरमब्रवीत् देवी हर्यरुक्षसैन्यानाम् ईश्वरः प्लवताम्बरः सुग्रीवः सत्त्वसम्पन्नः तव अर्थे कृतनिश्चयः स वानरसहस्राणां कोटिभिः अभिसंवृतः क्षिप्रं एषति वैदेही सुग्रीवः प्लवगाधिपः तौ च वीरौ नरवरौ सहितो रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैः विदमिष्यतः स गणं राक्षसां हत्वा नचिरात् रघुनन्दनः त्वामादाय वरारोहे स्वांपुरीं प्रति यास्यति समाश्वसिः भद्रं ते भव त्वं कालकाङ्क्षिणी क्षिप्रं द्रक्ष्यसि रामेण निहतं रावणं रणे निहते राक्षसेन्द्रे च स पुत्र अमात्य बान्धवे त्वं समेष्यसि रामेण शशाङ्केन इव रोहिणी क्षिप्रम् एष्यति काकुत्स्थः हरिरुक्ष प्रवरैः युतः यस्ते युधि विजित्य हरीन् शोकं व्यपनयिष्यति एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं च कृत्वा वैदेहीम् अभ्यवादयत्
राक्षसान् प्रवरान् हत्वा नाम विश्राव्य च आत्मनः समाश्वास्य च वैदेहीं दर्शयित्वा परं बलं नगरीमाकुलां कृत्वा वञ्चयित्वा च रावणं दर्शयित्वा बलं घोरं वैदेहीम् अभिवाद्य च प्रतिगन्तुं मनश्चक्रे पुनर्मध्येन सागरं ततः स कपिशार्दूलः स्वामि सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठम् अरिष्टम् अरिमर्दनः तुङ्गपद्मकजुष्टाभिः नीलाभिः वनराजीभिः स उत्तरीयमिव अम्बोदैः शृङ्गान्तर विलम्बिभिः बोध्यमानम् इव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तम् इव उद्धूतैः लोचनैः इव धातुभिः तोयोगनिस्वनैः मन्द्रैः प्रअदीतम् इव पर्वतं प्रगीतम् इव विस्पष्टं नानाप्रस्रवणस्वनैः देवदारुभिः उद्धूतैः ऊर्ध्वबाहुम् इव स्थितं प्रपातजलनिर्घोषैः प्राकृष्टम् इव सर्वतः वेपमानम् इव श्यामैः कम्पमानैः शरद्वनैः वेणुभिः मारुत उद्धूतैः कूजन्तम् इव कीचकैः निःश्वसन्तम् इव अमर्षात् घोरैः आशीविशोत्तमैः नीहारकृतगम्भीरैः ध्यायन्तम् इव गह्वरैः मेघपादनिभैः पादैः प्रक्रान्तम् इव सर्वतः जृम्भमाणमिव आकाशे शिखरैः अभ्रमालिभिः कूटैश्च बहुदाकीर्णं शोभितं बहुकन्दरैः सालतालैश्च कर्णैश्च वंशैश्च बहुभिर्वितं लतावितानैर्विततैः पुष्पवद्भिः अलङ्कृतं नानामृगगणैः कीर्णं धातुनिष्यन्दभूषितं बहुप्रस्रवणोपेतं शिलासञ्चयसङ्कटं महर्षियच्च गन्धर्व किन्नर उरगसेवितं लतापादपसम्पादं सिंह अधिष्ठितकन्धरं व्याघ्रादिभिः समाकीर्णं स्वादुमूलफलद्रुमम् आरुरोह अनिलसुतः पर्वतं प्लवगोत्तमः रामदर्शनशीघ्रेण प्रहर्षेण अभिचोदितः तेन पादलता तल आक्रान्ता रम्येषु गिरिशानिषु स घोषाः समशीर्यन्त शिलाः चूर्णीकृताः ततः स ताम् आरुह्य शैलेन्द्रं व्यवर्धत महाकपिः दक्षिणादुत्तरं पारं प्रार्थयन् लवणाम्बसः अधिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीम उरग निषेवितं स मारुत इव आकाशं मारुतस्य आत्मसम्भवः प्रपेदे हरिशार्दूलः दक्षिणात् उत्तरं दिशं स तदा पीडितः तेन कपिना पर्वतोत्तमः ररासविविधैर्भूतैः प्राविशद् वसुधातलं कम्पमानैश्च शिखरैः पतद्भिः अपि च द्रुमैः तस्य वेग उन्मथिताः पादपा पुष्पशालिनः निपेतुः भूतले भग्नाः शक्रायुधहता इव कन्दर उदर संस्थानां पीडितानां महौजसा सिंहानां निनदः भीमः नभो बिन्दन् हि शुश्रुवे स्रस्तव्याविद्धवसनाः व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनः दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवाः व्यवेष्टन्तमः अहयः किन्नर उरगगन्धर्व यक्षविद्याधराः तथा पीडितं तं नगवरं त्यक्त्वा गगनमास्थिताः स च भूमिधरः श्रीमान् बलिना तेन पीडितः स वृक्षशिखर उदग्रः प्रविवेश रसातलं 10 योजनविस्तार 30 योजनम् उच्छ्रितः धरण्यां समतां यातः स बभूव धराधरः स लिलिङ्गैषुः भीमं स लीलं लवनार्णवं कल्लोल आस्फालवेलान्तम् उत्पपात नभो हरिः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 55 सर्गः सीतारामाभ्यां नमः। 57 सर्गः आप्लुत्य स महावेगः पक्षवानिव पर्वतः भुजङ्गयच्छ गन्धर्व प्रबुद्ध कमलोत्फलं स चन्द्रकुमुदं रम्यं स अर्ककारण्डवं शुभं तिष्य श्रवणकादम्बम् अभ्रशैवल शाद्वलं पुनर्वसु महामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वाति हंसविलासितं वातसङ्गातजालोर्मि चन्द्रांशु शिशिर अम्बुमत् हनुमान परिश्रान्तः पुप्लुवे गगन अर्णवं ग्रासमानैव आकाशं तारादिपव उल्लिकन् हरन्निव स नक्षत्रं गगनं स अर्कमण्डलम् अभारम् अपरिश्रान्तं च अम्बुदिं सम् अगाहत हनुमान् मेघजालानि विकर्षन् निवगच्छति पाण्डुर अरुण वर्णानि नीलमाञ्जिष्टकानि च हरित अरुण
वर्णानि महा अभ्राणि च काशिरे प्राविशन् अभ्रजालानि निष्क्रमश्च पुनः पुनः प्रकाशश्च अप्रकाशश्च चन्द्रमा इव दृश्यते विविध अभ्रगण आपन्न गोचरः धवलाम्बरः दृश्य अदृश्य तनुर्वीरः तथा चन्द्रायते अम्बरे ताक्ष्यमाणः गगने स बभौ वायुनन्दनः धारयन्मेघवृन्दानि निष्पतंश्च पुनः पुनः नदन्नादेन महता मेघस्वनमहास्वनः प्रवरान् राक्षसान् हत्वा नाम विश्राव्य च आत्मनः आकुलां नगरीं कृत्वा व्यथयित्वा च रावणम् अर्दयित्वा महावीरान् वैदेहीम् अभिवाद्य च आजगाम महातेजाः पुनर्मध्येन सागरं पर्वतेन्द्रं सुनाभं च सम् उपस्पृश्य वीर्यवान् ज्यामुक्तैव नाराचः महावेगः अभ्युपागमत् स किञ्चित् आरात् सम्प्राप्तः सम् आलोक्य महागिरिं महेन्द्रं मेघसङ्काशं ननाद स महाकपिः स पूरयामास कपिः दिशः दश समन्ततः नदन्नादेन महता मेघस्वनमहास्वनः स तं देशम् अनुप्राप्तः सुहृद्दर्शनलालसः ननाद सुमहानादं लाङ्गूलं चापि अकम्पयत् तस्य नानद्यमानस्य सुपर्ण आचरिते पथि फलतीव अस्य घोषेण गगनं स अर्कमण्डलं ये तु तत्र उत्तरे कोले समुद्रस्य महाबलाः पूर्वं संविष्टिताः शूराः वायुपुत्र दिदिक्षवः महतो वायुनुन्नस्य तोयदस्य इव निस्वनं शुश्रूस्ते तदा घोषम् ऊर्वेगं हनुमतः ते दीनमनसः सर्वे शुश्रुवुः काननौकसः वानरेन्द्रस्य निर्घोषं पर्जन्य निनदोपमं निशम्यत नदतः नादं वानरास्ते समन्ततः बभूवुः उत्सुकाः सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवान् स हरिश्रेष्ठः प्रीतिसमृष्टमानसः उपामन्त्र्य हरीन् सर्वान् इदं वचनमब्रवीत् सर्वथा कृतकार्यो असौ हनुमान् न अत्र संशयः न हि अस्य अकृतकार्यस्य नाद एवं विधो भवेत् तस्य बाहु ऊर्वेगं च निनादं च महात्मनः निशम्य हरयः हृष्टाः समुत्पेतुः यतस्ततः ते नगाग्रात् नगाग्राणि शिखराणि च प्रकृष्टाः समपद्यन्त हनुमन्तं दिदृक्षवः ते प्रीताः पादप अग्रेषु गृह्य शाखाम् अवस्थिताः वासांसि च प्रकाशानि समाविद्यन्तवानराः गिरिगह्वरसंलीनः यथा गर्जति मारुतः एवं जगर्ज बलवान् हनुमान् मारुतात्मजः तम् अभ्रजगनसङ्काशम् आपतन्तं महाकपिं दृष्ट्वा ते वानराः सर्वे तस्तुः प्राञ्जलयस्तथा ततस्तु वेगवान् वीरः गिरेः गिरिनिबकपिः निपपात गिरेः तस्य शिखरे पादपाकुले हर्षेण आपूर्यमाणः असौ रम्ये पर्वतनिर्जरे छिन्नपक्षैव आकाशात् पपात धरणीधरः ततस्ते प्रीतमनसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्य उपतस्थिरे परिवार्य च ते सर्वे परां प्रीतिम् उपागताः प्रकृष्टवदनाः सर्वे तम् आगतम् उपायनानि च आदाय मूलानि च फलानि च प्रत्यचर्यन् हरिश्रेष्ठं हरयः मारुतात्मजं विनेदुः मुदिताः केचित् किलिकिलां तथा हृष्टाः पादपशाखाश्च आनिन्युः वानरर्षभाः हनुमांस्तु गुरोन् वृद्धान् जाम्बवत् प्रमुखांस्तथा कुमारमङ्गदं चैव स अवन्दत महाकपिः स ताभ्यां पूजितः पूज्यः कविभिश्च प्रसादितः दृष्टा देवी इति विक्रान्तः संक्षेपेण निवेदयत् निशसाद च हस्तेन गृहीत्वा वालिनसुतं रमणीये वनोद्देशे महेन्द्रस्य गिरेः तदा हनुमान् अब्रवीत् पृष्ठः तदा तान् वानरर्षभान् अशोकवनिका संस्था दृष्टा सा जनकात्मजा रक्ष्यमाणासु घोराभिः राक्षसीभिः अनिन्दिता एकवेणीधराबाला रामदर्शनलालसा उपवास परिश्रान्ता मलिना जटिलाकृशा ततो दृष्टा इति वचनं नहार्थम् अमृतोपमं निशम्य मारुतेः सर्वे मुदिता वानराः अभवन् श्वेड्यन्ति अन्ये नदन्ति अन्ये गर्जन्ति अन्ये महाबलाः चक्रुः किलिकिलाम् अन्ये प्रतिगर्जन्ति च अपरे केचित् उच्छ्रितलाङ्गूलाः प्रहृष्टाः कपिकुञ्जराः आयत अञ्जितदीर्घाणि लाङ्गूलानि प्रविव्यदुः अपरे तु हनुमन्तं श्रीमन्तं वानरोत्तमम् आप्लुत्य गृहशृङ्गेषु संस्पृशन्ति स्म हर्षिताः उक्तवाक्यं हनुमन्तम् अङ्गदस्तु तदा अब्रवीत् सर्वेषां हरिवीराणां मध्ये वाचम् अनुत्तमां सत्त्वे वीर्ये न ते केचित् समो वानर विद्यते यद् अवप्लुत्य विस्तीर्णं सागरं पुनरागतः जीवितस्य प्रदाता नः त्वम् एकः वानरोत्तम
तत्प्रसादा समयेष्यामः सिद्धार्थाः राघवेणः अहो स्वामिनी ते भक्तिः अहो वीर्यम् अहो धृतिः दृष्ट्या दृष्टा त्वया देवी रामपत्नी यशस्विनी दृष्ट्या त्यक्षति काकुत्स्थः शोकं सीतावियोगजं तदो अङ्गदं हनुमन्तं जाम्बवन्तं च वानराः परिवार्य प्रबुदिताः बेजिरे विपुलाः शिलाः उपविष्टा गिरेः तस्य शिलासु विपुलासु चेते श्रोतुकामाः समुद्रस्य लङ्घनं वानरोत्तमाः दर्शनं चापि लङ्कायाः सीताया रावणस्य च तस्तुः प्राञ्जलयः सर्वे हनुमत् वदनोन्मुखाः तस्थौ तत्र अङ्गदः श्रीमान् वानरैः बहुभिः वृतः उपास्यमानः विबुधैः दिवि देवपतिः यथा हनुमता कीर्तिमता यशस्विना तथा अङ्गदेन अङ्गनद्दबाहुना मुदा तद् अध्यासितम् उन्नतं महत् महीधर अग्रम ज्वलितं श्रियाभवत् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 57 सर्गः सीतारामाभ्यां नमः। सर्गः ततस्तस्य गिरेः शृङ्गे महेन्द्रस्य महाबलाः हनुमत्प्रमुखाः प्रीतिं हरयः जग्मुः उत्तमां प्रीतिमत्सु उपविष्टेषु वानरेषु महात्मसु तं ततः प्रति संहृष्टः प्रीतियुक्तं महाकपिं जाम्बवान् कार्यवृत्तान्तम् अपृच्छत् अनिलात्मजं कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते तस्यां चापि कथं वृत्तः क्रूरकर्मा दशाननः तत्त्वतः सर्वम् एतत् नः प्रब्रूहि त्वं महाकपे सम्मार्गिता कथं देवी किं च सा प्रत्यभाषत श्रुतार्थाः चिन्तयिष्यामः भूयः कार्यविनिश्चयं यश्च अर्थ तत्र वक्तव्यः गतैः अस्माभिः आत्मवान् रक्षितव्यं च यत् तत्र तद् भवान् व्यकरोतु नः स नियुक्तः ततस्तेन सम्प्रहृष्ट तनूरुहः नमस्यन् शिरसा देव्यै सीतायै प्रत्यभाषत प्रत्यक्षमेव भवतां महेन्द्र अग्रातकम् आप्लुतः उददेहे दक्षिणं पारं काङ्क्षमाणः समाहितः गच्छतश्च हि मे घोरं विघ्नरूपम् इव अभवत् काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं स्थितं पन्तानम् आवृत्य मेने विघ्नं च तं नगम् उपसङ्गम्य तं दिव्यं काञ्चनं नगम् उत्तमं कृता मे मनसा बुद्धिः भेतव्यो अयं मया इति च प्रहतस्य मया तस्य लाङ्गूलेन महागिरेः शिखरं सूर्यसङ्काशं व्यशीर्यत सहस्रदा व्यवसायं च तं बुद्ध्वा स होवाच महागिरिः पुत्र इति मधुरां वाणीं मनः प्रह्लादयन्निव पितृव्यं चापि मां विद्धि सखायं मातरीश्वरः मैनाकम् इति विख्यातं निवसन्तं महा उददौ पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः चन्दतः पृथिवीं चेरुः बाधमानाः समन्ततः श्रुत्वा रगानां चरितं महेन्द्रः पाकशासनः वज्रेण भगवान् पक्षौ चिच्छेद येषां सहस्रशः अहं तु मोचितः तस्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तः वरुणालये राघवस्य मया साह्यः वर्तितव्यम् अरिन्दम रामो धर्मभृतां श्रेष्ठः महेन्द्र समविक्रमः एतत् श्रुत्वा मया तस्य मैनाकस्य महात्मनः कार्यमावेद्य च गिरेः उद्धतं वै मनोमम तेन च अहम् अनुज्ञातः मैनाकेन महात्मना स चापि अन्तर्हितः शैलो मानुषेण पुष्पता शरीरेण महाशैलः शैलेन च महा उददौ उत्तमं जवमास्थाय शेषम् अध्वानमास्थितः ततो अहं सुचिरं कालं जवेन अभ्यागमं पथि ततः पश्यामि अहं देवीं सुरसां नागमातरं समुद्रमध्ये सा देवी वचनं च इदमब्रवीत् मम भक्ष्य प्रदिष्टस्त्वम् अमरैः हरिसत्तम ततस्त्वां भक्षयिष्यामि विहितः त्वं हि मे सुरैः एवमुक्तः सुरसया प्राञ्जलिः प्रणतस्थितः विवर्णवदनः भूत्वा वाक्यं च उदीरयं रामो दशरथिः श्रीमान् प्रविष्टः दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया च परन्तप तस्य सीता हृता भार्या रावणेन दुरात्मना तस्याः सकाशं दूतो अहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साहाय्यं विषये सति अथवा मैथिलीं दृष्ट्वा रामं च अक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता मया सा तु सुरसा कामरूपिणी अब्रवीत् न अतिवर्तेत कश्चित् एष वरो मम एवमुक्तः सुरसया 10 योजनमायतः ततो अर्धगुणविस्तारः बभूव अहं शनेन तु मत्प्रमाण अधिकं चैव व्याधितं तु मुखं तया तद्दृष्ट्वा व्याधितं तु आस्या ह्रस्वं हि अकरवं पुनः तस्मिन् मुहूर्ते च पुनर्बभूव अङ्गुष्ठसंमितः अभिपत्य आशु तद्वक्त्रं निर्गतो अहं तत्क्षणाद् अब्रवीत् सुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्धौ हरिष्ठे च गच्छ सौम्य यथा सुखं सम् आनय च वैदेही राघवेण महात्मना सुखी भव महाबाहो प्रीता अस्मि तव वानर ततो अहं साधु साधु इति सर्वभूतैः प्रशंसितः ततो अन्तरिक्षं विपुलं प्लुतो अहं गरुडो यथा
छाया मे निगृहीता च न च पश्यामि किञ्चन सोऽहं वेगस्तु दिशो दश विलोकयन् न किञ्चित् तत्र पश्यामि येन मे विहता गतिः अतः मे उत्पन्ना किं नाम गमने मम ईदृशः विघ्न उत्पन्नः रूपमत्र न दृश्यते अधो भागे तु मे दृष्टिः शोचतः पतिता तदा तत्र अद्राक्षम् अहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादमुक्तो अहं भीमया तया अवस्थितम् असम्भ्रान्तम् इदं वाक्यम् अशोभनं क्व असि गन्ता महाकाय क्षुदिताया मम ईप्सितः भक्षः प्रीणय मे देहं चिरम् आहारवर्जितं भाडमित्येव तां वाणीं प्रत्यगृह्णम् अहं ततः आस्य प्रमाणात् अधिकं तस्याः कायमपूरयं तस्याश्च आस्यं महद्भीमं वर्धते मम वक्षणे न तु मांसा न बुबुधे मम वा विकृतं कृतं ततो अहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्याः हृदयमादाय प्रपतामि नभस्थलं सा विसृष्टभुजा भीमा पपात लवणाम्बसी मया पर्वतसङ्काशा निकृत्त हृदया सती शृणोमि कगतानां च वाचः सौम्या महात्मनां राक्षसी सिंहिका भीमा क्षिप्रं हनेमता हता तां हत्वा पुनरेव अहं कृत्यम् आत्ययिकं स्मरन् गत्वा च अध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदेहे लङ्का यत्र गता पुरी अस्तं दिनकरे याते रक्षसां निलयं पुरीं प्रविष्टो अहम् अविज्ञातः रक्षोभिः भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तगणसप्रभा अट्टहासं विमुञ्चन्ति नारी कापि उत्थिता पुरः जिगांसन्तीं ततस्तां तु ज्वलत् अग्निशिरोरुहं सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतया अहं तया उदितः अहं लङ्कापुरी वीर निर्जिता विक्रमेण ते यस्मात् तस्मात् विजेता असि सर्वरक्षांसि अशेषतः तत्र अहं सर्वरात्रं तु विचरन् जनकात्मजां रावण अन्तःप्रगतः न च अपश्यं सुमध्यमां ततः सीताम् अपश्यंस्तु रावणस्य निवेशने शोकसागरमासाद्य न पारम् उपलक्षये शोचता च मया दृष्टं प्राकारेण अभिसंवृतं काञ्चनेन विकृष्टेन गृह उपवनम् उत्तमं सप्रकारम् अवप्लुत्य पश्यामि बहुपादपम् अशोकमनिका मध्ये शिंशुपा पादपः महान् तम् आरुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरात् शिंशुपा वृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलपत्राक्षीम् उपवासकृश आननां तद् एकवाससंवीतां रजोध्वस्तशिरोरुहां शोकसन्तापदीन अङ्गीं सीतां भर्तृहिते स्थितां राक्षसीभिः विरूपाभिः क्रूराभिः अभिसंवृतां मांसशोणितभक्ष्याभिः व्याघ्रीभिः हरिणीं यथा सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः एकवेणीधरादीना भर्तृचिन्तापरायणा भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्ता मर्तव्ये कृतनिश्चया कथञ्चित् मृगशावाची तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशुपावृक्षे पश्यन् अहम् अवस्थितः ततो हलहला शब्दं काञ्चीनोपरमिश्रितं शृणोमि अधिकगम्भीरं रावणस्य निवेशने ततो अहं परम उद्विग्नः स्वरूपं प्रत्यसंहरम् अहं च शिंशुपावृक्षे पक्षीव गहने स्थितः ततो रावणश्च महाबलः तं देशमनुसम्प्राप्तः यत्र सीता अभवत् स्थिता तं दृष्ट्वा अथ वरारोहा सीता रक्षोगणेश्वरं सङ्कुच्य ऊरुस्तनौपेन बाहुभ्यां परिरभ्य च वित्रस्तां परम उद्विग्नां वीक्ष्य माणाम् इतस्ततः त्राणं कञ्चिदपश्यन्तीं वेपमानां तपस्विनीं तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्षिराः पतितः बहुमन्यस्व माम् इमाम् इति यदि चेत् त्वं तु मां दर्पात् न अभिनन्दसि गर्विते द्विमासान् अन्तरं सीते पास्यामि रुधिरं तव एतत् श्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीता वचनमुत्तमं राक्षस अधम रामस्य भार्याम् अमित तेजसः इक्ष्वाको वंशनाथस्य स्नुषां दशरथस्य च अवाच्यं वदतः जिह्वा कथं न पतिता तव किं सिद्वीर्य तव अनार्य यो मां भर्तुः असन्निधौ अपहृत्य आगतः पाप तेन अदृष्टः महात्मना न त्वं रामस्य सदृशः दास्ये अपि अस्य च न युज्यसे अजेयः सत्यवाक् शूरः रणश्लाघी च राघवः जानक्या परुषं वाक्यम् एव मुक्तः दशाननः जज्ज्वाल सहसा कोपात् चितास्त इव पावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धः स्त्रीभिः
हाहा कृतं तदा स्त्रीणां मध्या समुत्पत्य तस्य भार्या दुरात्मनः वरा मन्दोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया स मदनार्दितः सीतया तव किं कार्यं महेन्द्र समविक्रम मया सह रमस्व अद्य मद्विशिष्टा च न जानकी देवगन्धर्वकन्याभिः यच्च कन्याभिरेव च सार्धं प्रभोः रमस्व इति सीतया किं करिष्यसि ततस्ताभिः समेताभिः नारीभिः स महाबलः उत्थाय सहसा नीतः भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यः विकृताननाः सीतां निर्भर्सयामासुः वाक्यैः क्रूरैः सुदारुणैः तृणवद्भाषितं तासां गणयामास जानकी गर्जितं च तथा तासां सीतां प्राप्य निरर्थकं वृथा गर्जितनिश्चेष्टा राक्षस्यः पिशिताशनाः रावणाय शशंसुस्ताः सीता व्यवसितं मखत् ततस्ताः सहिताः सर्वा विहत आशा निरुद्यमाः परिक्लिश्य समस्ताः ताः निद्रावशमुपागताः तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीनां प्रशुशोच सुदुःखिता तासां मध्या समुत्थाय त्रिजटा वाक्यमब्रवीदात्मानं खादत क्षिप्रं न सीतामसिते क्षणां जनकस्य आत्मजां साध्वीं स्नुषां दशरथस्य च स्वप्नः हि अद्य मया दृष्टः दारुणः रोमहर्षणः रक्षसां च विनाशाय भर्तुः अस्याः जयाय च अलम् अस्मान् परित्रातुं राघवात् राक्षसी गणम् अभियाचाम वैदेहीं एतद् हि मम रोचते यदि हि एवं विधः स्वप्नः दुःखितायाः प्रदृश्यते सा दुःखैः विविधैः मुक्ता सुखम् आप्नोति अनुत्तमं प्रणिपात प्रसन्ना हि मैथिली जनकात्मजा अलम् एषा परित्रातुं राक्षसः महतो भयात् ततः सा ह्रीमती बाला भर्तृविजयहर्षिता अवोचत् यदि तत् तथ्यं भवेयं शरणं हि वः तां च अहं तादृशीं दृष्ट्वा सीताया दारुणां दृशां चिन्तयामास विश्रान्तः न च मे निर्वृतं मनः सम्भाषणार्थे च मया जानक्याः चिन्तितो विधिः इक्ष्वाकुकुलवंशः तु स्तुतः मम पुरस्कृतः श्रुत्वा तु गदितं वाचं राजर्षि गणभूषितां प्रत्यभाषत वाग्देवी बाष्पैः पिहितलोचना कस्त्वं केन कथं च इह प्राप्तः वानरपुङ्गव का च रामेण ते प्रीतिः तन्मे शंसितुमर्हसि तस्याः तद्वचनं श्रुत्वा अहमपि अब्रुवं वचः देवी रामस्य भर्तुः ते सहायः भीमविक्रमः सुग्रीवो नाम विक्रान्तः वानरेन्द्र महाबलः तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिह आगतं भर्त्रा सम्प्रहितः तुभ्यं रामेण अक्लिष्टकर्मणा इदं तु पुरुषव्याघ्रः श्रीमान् दाशरथिः स्वयम् अङ्गुलीयम् अभिज्ञानम् अदात् तुभ्यं यशस्विनी तद् इच्छामि त्वया आज्ञप्तं देवी किं करवाणि अहं रामलक्ष्मणयोः पार्श्व नयामि त्वं किम् उत्तरम् एतत् श्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्पाट्य राघवो मां नयतु इति प्रणम्य शिरसा देवीम् अहम् आर्याम् अनिन्दितां राघवस्य मनोह्लादम् अभिज्ञानम् अयाचिषम् अतः माम् अब्रवीत् सीता गृह्यताम् अयम् उत्तमः मणिः येन महाबाहु रामः त्वां बहुमन्यते इत्युक्त्वा तु वरारोह मणिप्रवरमुत्तमं प्रायच्छत् परम उद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्य अहं राजपुत्रे समाहितः प्रदक्षिणं परिक्रामम् इह अभ्युद्गतं मानसः उत्तरं पुनरेवाह निश्चित्य मनसा तदा हनुमन् मम वृत्तान्तं वक्तुमर्हसि राघवे यदा श्रुत्वा एव न चिरात् तौ उभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरौ उपययातां तथा कुरु यद् अन्यथा भवेत् एतत् द्वौ मासौ जीवितं मम न मां द्रक्ष्यति काकुत्स्थः म्रिये सा अहम् अनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधः माम् अभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषम् अनन्तरं ततो अवर्धत मेकायः तदा पर्वतसन्निभः युद्ध आकाङ्क्षी वनं तस्य विनाशयितुम् आरभे तद्भग्नं वनखण्डं तु भ्रान्तत्रस्तमृगद्विजं प्रतिबुद्ध्य निरीक्षन्ते राक्षस्यः विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः सम् अभ्यागताः क्षिप्रं रावणाय आचचक्षिरे राजन् वनम् इदं दुर्गं तव भग्नं दुरात्मना वानरेण हि अविज्ञाय तव वीर्यं महाबल तस्य दुर्बुद्धिता राजन् तव विप्रियकारिणः वदम् आज्ञापय क्षिप्रं यथा असौ न पुनर्व्रजे तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा बहुदुर्जया राक्षसाः किङ्करा नाम रावणस्य मनोनुगाः तेषाम् 80,000 शूलमुद्गरपाणिनां मया तस्मिन् वनोदेशे परिगेण निषूदितं तेषां तु हतशिष्टा एते
गता लघुविक्रमाः निगतं च मया सैन्यं रावणाय आचचक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमुत्तमं तत्रस्थान् राक्षसान् हत्वा 100 स्तम्भेन वै पुनः ललामभूतः लङ्काया मया विध्वंसितो रुषा ततः प्रहस्तस्य सुतं जम्बुमालिनम् आदिशत् राक्षसैर्बहुभिः सार्धं घोररूपैः भयानकैः तम् अहं बलसम्पन्नं राक्षसं रणकोविदं परिगेण अतिघोरेण सूदयामि सः अनुगं तच्छ्रुत्वा राजशेन्द्रः तु मन्त्रिपुत्रान् महाबलान् पदाति बलसम्पन्नान् प्रेषयामास रावणः परिगेण एव तान् सर्वान् नयामि यमसाधनं मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रगान् शूरान् प्रेषयामास रावणः तान् अहं सह सैन्यान् वै सर्वान् एव अभ्यसूदयम् ततः पुनर्दशग्रीवः पुत्रम् अक्षमहाबलं बहुभिः राक्षसैः सार्धं प्रेषयामास संयुगे तं तु मन्दोदरी पुत्रं कुमारं रणपण्डितं सहसाकं समुद्यन्तं पादयोश्च गृहीतवान् तम् आसीनं शतगुणं भ्रामयित्वा व्यपेशयं तम् अक्षम् आगतं भग्नं निशम्य च दशाननः ततश्च इन्द्रजितं नाम द्वितीयं रावणः सुतं व्याधिदेश सुसंक्रुद्धः बलिनं युद्धदुर्मदं तच्चापि अहं बलं सर्वं तं च राक्षसपुङ्गवं नष्ट ओजसं रणे कृत्वा परं हर्षम् उपागतः महतापि महाबाहुः प्रत्ययेन महाबलः प्रहितः रावणेन एष सह वीरैः मद उद्धतैः सो अविषह्यं हि मां बुद्ध्वा स्वसैन्यं च अवमर्दितं ब्रह्मणः अस्त्रेण स तु मां प्रबुद्ध्वा च अतिवेगिनः रज्जुभिश्चापि बध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा माम् उपागमन् दृष्ट्वा सम्भाषितः च अहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वदं तत्सर्वं च रणे तत्र सीतार्थम् उपजल्पितं तस्याः तु दर्शन आकाङ्क्षी प्राप्तः त्वद्भवनं विभो मारुतस्य औरसः पुत्रः वानरः हनुमानहं रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं सो अहं दौत्येन रामस्य त्वत्सकाशमिह आगतः शृणु चापि समादेशं यदहं प्रब्रवीमि ते राक्षसेश हरीशः त्वां वाक्यमाह समाहितं सुग्रीवश्च महाभागः स त्वां कौशलमब्रवीत् धर्मार्थकामसहितं हितं पथ्यम् उवाचः वसतः हृष्यमूके मे पर्वते विपुलद्रुमे राघवः रणविक्रान्तः मित्रत्वं समुपागतः तेन मे कथितं राजन् भार्या मे रक्षसा हृता तत्र साहाय्यहेतोः मे समयं कर्तुम् अर्हसि वालिना हृतराज्येन सुग्रीवेण सह प्रभुः चक्रे अग्निसाक्षिकं सख्यं राघवः सह लक्ष्मणः तेन वालिनमाहत्य शरेण एकेन संयुगे वानराणां महाराजः कृतः संप्लवतां प्रभुः तस्य साहाय्यम् अस्माभिः कार्यं सर्वात्मना तु इह तेन प्रस्थापितः तुभ्यं समीपम् इह धर्मतः क्षिप्रमानीयतां सीता दीयतां राघवस्य च यावत् न हरयः वीराः विदमन्ति बलं तव वानराणां प्रभावो अयं न केन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजः त्वाम् आह इति अभिहितः मया माम् ऐच्छत ततो रुष्टचक्षुषा प्रदहन्निव तेन वद्यो अहम् आज्ञप्तः रक्षसा रौद्रकर्मणा मत्प्रभावम् अविज्ञाय रावणेन दुरात्मना ततो विभीषणः नाम तस्य भ्राता महामतिः तेन राक्षसराजश्च याचितः मम कारणात् नैवं राक्षसशार्दूल त्यज्यताम् एष निश्चयः राजशास्त्रव्यपेतः हि मार्गः संलक्ष्यते त्वया दूतवद्या न दृष्टा हि राजशास्त्रेषु राक्षस दूतेन वेदितव्यं च यथा अभिहितवादिना सुमहति अपराधे अपि दूतस्य अतुलविक्रम विरूपकरणं दृष्टं न वदो अस्ति हि शास्त्रतः विभीषणेन एव मुक्तः रावणः सन्दिदेशतान् राक्षसान् तदेव अद्य लाङ्गूलं दह्यताम् इति ततः तस्य वच श्रुत्वा मम पुच्छं समन्ततः वेष्टितं शनवल्कैश्च पट्टैः कार्पासकैः तदा राक्षसाः सिद्धसन्नाहाः ततस्ते चण्डविक्रमाः तदा दीप्यन्त मे पुच्छं हनन्तः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैः यन्त्रितस्य च राक्षसैः न मे पीडा अभवत् काचित् दिदृक्षोः नगरीं दिवा
ततस्ते राक्षसाः शूराः बद्धं माम् अग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः। ततो अहं सुमहद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्थः स्थितः पुनः आयसं परिगृह्य तानि रक्षांसि असूदयम्। ततस्तत् नगरद्वारं वेगेन प्लुतवान् अहं पुच्छेन च प्रदीप्तेन तां पुरीं साटगोपुरां दहामि अहम् असम्भ्रान्तः युगान्त अग्निरिव प्रजाः विनष्टा जानकी व्यक्तं न हि अदग्धः प्रदृश्यते लङ्कायाः काश्चित् उद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धा सीता न संशयः रामस्य च महत्कार्यं मया इदं विफलीकृतम् इति शोकसमाविष्टः चिन्ताम् अहम् उपागतः। ततो अहं वाचम् अश्रौषं चारणानां शुभाक्षरं जानकी न च दग्धा इति विस्मय उदन्तभाषिणं। ततो मे बुद्धिरुत्पन्ना श्रुत्वा ताम् अद्भुतां गिरम् अदग्धा जानकी इत्येव निमित्तैः च उपलक्षितं। दीप्यमाने तु लाङ्गूले न मां दहति पावकः हृदयं च प्रकृष्टं मे वाताः सुरभिगन्धिनः। तैः निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च दृष्ट अर्थैः अभवं हृष्टमानसः पुनर्दृष्टा च वैदेही विसृष्टश्च तथा तया पुनः। ततः पर्वतमासाद्य तत्र अरिष्टम् अहं पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया। ततः श्वसनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्तारम् अहम् आक्रम्य भवतः दृष्टवान् इह राघवस्य प्रसादेन भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वम् अनुष्ठितम्। एतत् सर्वं मया तत्र यतावत् उपपादितं तत्र यत् न कृतं शेषं तत्सर्वं क्रियतामिति। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 58 सर्गः। सीतारामाभ्यां नमः। 59 सर्गः। एतदाख्याय तत्सर्वं हनुमान् मारुतात्मजः भूयः सम् उपचक्राम वचनं वक्तुम् उत्तरं सफलः राघव उद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीतायाः मम च प्रीणितं मनः आर्यायाः सदृशं शीलं सीतायाः प्लवकर्षभाः तपसा धारयेत् लोकान् क्रुद्धा वा निर्दहेतपि सर्वथा अतिप्रकृष्टो असौ रावणः राक्षसेश्वरः यस्य तां स्पृशतः गात्रं तपसा न विनाशितं न तद् अग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती जनकस्य सुधा कुर्यात् यत् क्रोधकलुषीकृता जाम्बवत् प्रमुखान् सर्वान् अनुज्ञाप्य महाकपीन् अस्मिन् एवं गते कार्ये भवतां च निवेदिते न्यायं स्म सह वैदेह्या द्रष्टुं तौ पार्थिवात्मजौ अहमेको अपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलं किं पुनः सहितः वीरैः बलवद्भिः कृतात्मभिः कृत अस्त्रैः प्लवगैः शक्तैः भवद्भिः विजयैषिभिः अहं तु रावणं युद्धे स सैन्यं स पुरस्सरं सह पुत्रं वदिष्यामि सहोदर युतं युधि भ्रामम् अस्त्रं च रौद्रं च वायव्यं वारुणं तथा यदि शक्रजितः अस्त्राणि दुर्निरीक्ष्याणि संयुगे तानि अहं निहनिष्यामि विदमिष्यामि राक्षसान् भवताम् अभ्यनुज्ञातः विक्रमः मे रुणद्धि तं मया अतुला विसृष्टा हि शैलवृष्टि निरन्तरा देवान् अपि रणे हन्यात् किं पुनः तान् निशाचरान् भवताम् अनुज्ञातः विक्रमो मे रुणद्धि मां सागरो अपि अतियात् वेळां मन्दरः प्रचलयेत् अपि न जाम्बवन्तं समरे कम्पयेत् अरिवाहिनी सर्वराक्षससङ्गानां राक्षसा ये च पूर्वजाः अलं एको अपि नाशाय वीरः वालिसुतः कपिः प्लवगस्य ऊरुवेगेन नीलस्य च महात्मनः मन्दरो अपि अवशीर्येत किं पुनः युधि राक्षसाः स देव असुरयूप यक्षेषु गन्धर्व उरगपक्षिषु मैन्दस्य प्रतियोद्धारं शंसत द्विविधस्य वा अश्विपुत्रौ महावेगौ एतौ प्लवगसत्तमौ एतयोः प्रतियोद्धारं न पश्यामि रणाजिरे मयैव निगता लङ्का दग्धा भस्मीकृता पुरी राजमार्गेषु सर्वेषु नाम विश्रावितं मया जयति अतिबलो रामः जय लक्ष्मणश्च महाबलः राजा जयति सुग्रीवः राघवेण अभिपालितः अहं कोसलराजस्य दासः पवनसम्भवः
हनुमानिति सर्वत्र नाम विश्रावितं मया अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्तात् शिंशुपामूले साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघरेखा परिवृता चन्द्ररेखेव निष्प्रभा अचिन्तयन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी अनुरक्ता हि वैदेही रामे सर्वात्मना शुभा अनन्यचित्ता रामेण पौलोमी इव पुरन्दरे तद् एकवाससंवीता रजोध्वस्ता तथैव च सा मया राक्षसी मध्ये तर्जयमाना मुहुर्मुहुः राक्षसीभिः विरूपाभिः दृष्टा हि प्रमदावने एकवेणीधरादीना भर्तृचिन्तापरायणा अधशय्या विवर्णाङ्गी पद्मिनीव हिमोदये रावणात् विनिवृत्तार्था मर्तव्यकृतनिश्चया कथञ्चित् मृगशावाची विश्वासम् उपपादिता ततः सम्भाषिता चैव सर्वम् अर्थं प्रकाशिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिम् उपागता नियतः सम् उदाचारः भक्तिः भर्तरी च उत्तमा यत् न हन्ति दशग्रीवं स महात्मा दशाननः निमित्तमात्रं रामस्तु वदे तस्य भविष्यति सा प्रकृत्या एव तन्वङ्गी तद्वियोगाच्च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुतां गता एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वम् उपकल्प्यताम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 59तमः सर्गः सीतारामाभ्यां नमः। 60तमः सर्गः तस्य तद्वचनं श्रुत्वा वालिसूनुः अभाषत अश्विपुत्रो महावेगो बलवन्तौ प्लवङ्गवौ पितामह वर उत्सेकात् परमं दर्पम् आस्थितौ अश्विनोः माननार्थं हि सर्वलोक पितामहः सर्व अवध्यत्वम् अतुलम् अनयोः दत्तवान् पुरा वर उत्सेखेन मत्तौ च प्रमत्य महतीं चमूं सुराणाम् अमृतं वीरो पीतवन्तौ महाबलौ एतौ एव हि संक्रुद्धौ स बाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः अहमेको अपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसाहन्तुं रावणं च महाबलं किं पुनः सहितः वीरैः बलवद्भिः कृत आत्मभिः कृत अस्त्रैः प्लवगैः शक्तैः भवद्भिः विजयैषिभिः वायुसूनोः बलेन एव दग्धा लङ्का इति नः श्रुतं दृष्टा देवी न च आनीता इति तत्र निवेदितुं न युक्तम् इव पश्यामि भवद्भिः ख्यातपौरुषैः न हि वः प्लवने कश्चित् न अपि कश्चित् पराक्रमे तुल्यः स अमरदैत्येषु लोकेषु हरिसत्तमाः जित्वा लङ्कां स रक्षौगां हत्वा तं रावणं रणे सीताम् आदाय गच्छामः सिद्धार्था हृष्टमानसाः तेषु एवं हत वीरेषु राक्षसेषु हनुमता किम् अन्यत् अत्र सकर्तव्यं गृहीत्वा याम जानकीं रामलक्ष्मणयोर्मध्ये न्यस्याम जनकात्मजां किं वेलीकैः तु तान् सर्वान् वानरर्षभान् वयमेव हि गत्वा तान् हत्वा राक्षसपुङ्गवान् राघवं द्रष्टुमर्हामः सुग्रीवं सह लक्ष्मणं तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः उवाच परमप्रीतः वाक्यम् अर्थवित् न एषा बुद्धिः महाबुद्धे यद्ब्रवीषि महाकपे विचेतुं वयम् आज्ञप्ता दक्षिणां दिशमुत्तमां न आनेतुं कपिराजेन नैव रामेण धीमता कथञ्चित् निर्जितां सीताम् अस्माभिः न अभिरोचयेत् राघवः नृपशार्दूलः कुलं व्यपदिशन् स्वकं प्रतिज्ञाय स्वयं राजा सीता विजयम् अग्रतः सर्वेषां कपि मुख्यानां कथं मिथ्या करिष्यति विफलं कर्म च कृतं भवेत् तुष्टिः न तस्य च वृथा च दर्शितं वीर्यं भवेत् वानरपुङ्गवाः तस्मात् गच्छाम वै सर्वे यत्र रामः स लक्ष्मणः सुग्रीवश्च महातेजाः कार्यस्य अस्य निवेदने न तावदेषामतिः अक्षमानः यथा भवान् पश्यति राजपुत्र यथा तु रामस्य मतिः विनष्टा तथा भवान् पश्यतु कार्यसिद्धिम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 60तमः सर्गः सीतारामाभ्यां नमः।